श्रीरङ्गनाथपादुकासहस्रं पद्धति 11 सञ्चारपद्धतिः अनुष्टुप् अग्रतस्ते गमिष्यामि मृद्नन्दी कुशकण्टकान् इति सीतापि यद्वृत्तिमियेष प्रणमामि तां वसन्तमालिका शरदशतमम्बपादुके स्यां समयाहूदपितामहस्तुतानि मणिमण्डपिकासु रङ्गभर्तुस्त्वदधीनानि गदागतानि पश्यन् त्वदधीनपरिक्रमो मुकुन्दस्तदधीनस्तव पादुके विहारः इतरेतरपारतन्त्र्यमिद्धं युवयोः सिद्धमनन्यतन्त्रभूम्नोः रजसा तमसा च दुष्टसत्त्वे गहने चेतसि मामके मुकुन्दः उचितं मृगया विहारमिच्छन् भवती मादृतपादुके पदाभ्याम् क्षमया जगदामपि त्रयाणामवने देवि पदावनि त्वयैव अभिगम्य तमोऽपि संश्रितानामभिगन्ता भवति स्वयं मुकुन्दः शिरसा भवतीं दधाति कश्चिद्विधृतः कोऽपि पदस्पृशा भवत्या उभयोर्मधुवैरिपादरक्षे त्वदधीनां गदिमामनन्ति सन्तः स्पृशतः शिरसा पदेन च त्वां गदिमुद्दिश्य मुकुन्दपादुके द्वौ अवरोहति पश्चिमः पदात् स्वादधिरोहत्यनखस्तदेव पूर्वः समयेष्वपदिश्य जैत्रयात्रां विविधान्तपुरवागुराव्यतीतः नियतं मणिपादुके भवत्या रमते वर्त्मनि रङ्गसार्वभौमः निजसंहननप्रसक्तलास्यं चरदि त्वामधिरुह्य रङ्गनाथः पदरक्षिणि पावनत्वमास्तां रसिकास्वादमदः परं न विद्मः पदयोरनयोः परस्य पुंसस्तदनुग्राह्य विहारपद्धतेर्वा शिरसो मणिपादुके श्रुतीनां मनसो वा मम भूषणं त्वमेका कृपया मधुवैरिपादरक्षे कठिने चेतसि मामके विहर्तुं मकुटेषु दिवौकसां विधत्ते भवदीरत्नविसंस्तुलेषु योग्यां चरणद्वयमर्भकस्य शौरेशरदम्भोरुह चादुरीधुरीणं शकडासुरताडनेऽपि गुप्तं तव शक्र्या किल पादुके तदासीत् इन्द्रवज्र उत्तस्तुषोरङ्गशयस्य शेषा दास्थानसिंहासनमारुरुक्षोः मध्ये निशान्तं मणिपादुके त्वां लीला पदन्याससखीं प्रपद्ये प्राप्ताधिकाराः पदयः प्रजानामुत्तं सिदामुत्तम पादुके त्वां रङ्गे शिदुस्वैरविहारकाले
संयोजयन्त्यङ्घ्रिसरोजयुग्मे उपजाति त्वयानुबद्धां मणिपादरक्षे लीलागतिं रङ्गशयस्य पुंसः निशामयन्तो न पुनर्भजन्ते संसारकान्तार गदागदानि व्यूहानुपूर्वीरुचिरान् विहारान् पदक्रमेण प्रतिपद्यमाना बिभर्षि नित्यं मणिपादुके त्वं मुरद्विषो मूर्तिरिव त्रिलोकीं पदेषु मन्देषु महत्स्वपि त्वं निरन्ध्रसंश्लेषवती मुरारेः प्रत्यायनार्थं किल पादुके न स्वाभाविकं दर्शयसि प्रभावं कृपाविशेषात् क्षमया समेतां प्रवर्तमानां जगदो विभूत्यै अवैमि नित्यं मणिपादुके त्वामाकस्मिकीं रङ्गपदेः प्रसक्तिम् उपागतानामुपतापशान्त्यै सुखावगाहां गतिमुद्वहन्तीं पश्यामि शौरेः पदवाहिनीं त्वां निम्नेषु तुङ्गेषु च निर्विशेषाम् सह प्रयादा सततं प्रयाणे प्राप्तासने संश्रितपादपीठा अलङ्घनीया सहजेन भूम्ना छायेव शौरेर्मणिपादुके त्वं पदस्पृशारङ्गपदिर्भवत्या विचक्रमे विश्वमिदं क्षणेन तदस्य मन्ये मणिपादरक्षे त्वयैव विख्यातमुरुक्रमत्वं सञ्चारयन्ती पदमन्वतिष्ठः सहायकृत्यं मणिपादरक्षे मातस्त्वमेका मनुवंशगोप्तुर्गोपायतो गौतमधर्मदारान् वसन्ततिलकं त्वत्तस्त्रिविष्टपचरान् सपत्नयिष्यन्नारुह्य तार्क्ष्यमवरुह्य च तत्क्षणेन शुद्धान्तभूमिषु पुनर्मणिपादरक्षे विश्राम्यदि त्वयि विहारवशेन शौरिः विक्रम्य भूमिमखिलां बलिना प्रतिष्ठां देवे पदावनि दिवं परिमाधुगामे आसीदतो दिनकरस्य करोपतापात् संरक्षितुं पदसरोजमुपर्यभूस्त्वं त्वत्सङ्गमान्ननुसगृद्विधि संप्रयुक्ता शुद्धिं परामधिजगाम शिवत्वहेतुं रङ्गाधिराज पदरक्षिणि कीदृशी सा गङ्गा बभूव भवदीय गदागतेन वृद्धिं गवां जनयितुं भजदा विहारान् कृष्णेन रङ्गरसिकेन कृताश्रयायाः सञ्चारतस्तव तदा मणिपादरक्षे वृन्दावनं सपदि नन्दनतुल्यमासीत् मादस्त्रयीमयतया चरणप्रमाणे द्वे विक्रमेषु विविधेषु सहायभूते नाथस्य साधु परिरक्षणकर्मणि त्वं दुष्कृद्विनाशनदशासु विहङ्गराजः
पादावनि क्वचन विक्रमणे भुजानां पञ्चायुधि कररुहैर्भजते विकल्पं नित्यं त्वमेव नियता पदयोर्मुरारेस्तेनासि नूनमविकल्पसमाधियोग्या अक्षेत्रविद्भिरधिगन्तुमशक्य वृत्तिर्मातस्त्वया निरवधिर्निधिरप्रमेयः रथ्यान्तरेषु चरणावनि रङ्गसङ्गी वात्सल्यनिघ्नमनसा जनसात्कृतोऽसौ सम्पद्यते समुचितं क्रममाश्रयन्त्या सद्वर्त्मना भगवतोऽपि गतिर्भवत्या इष्टे पदावनि पुनः क इवेतरेषां व्यावर्तनस्य विषमादपथप्रचारात् रङ्गेश्वरेण सहलास्य विशेषभाजो लीलोचितेषु तव रत्नशिलातलेषु मध्ये स्थितानि कदिचिन्मणिपादरक्षे सभ्यान्विशेषमनुयोक्तुमिति प्रदीमः नित्यं पदावनि निवेश्य पदं भवत्यां निष्पन्दकल्पपरिमेयपरिच्छदानि शृङ्गारशीतलतराणि भवन्ति काले रङ्गेश्वरस्य ललितानि गदागदानि भोगार्चनानि कृतिभिः परिकल्पितानि प्रीत्यैव रङ्गनृपतिः प्रतिपद्यमानः पश्यत्सु नित्यमितरेषु परिच्छदेषु प्रत्यासनं भजति काञ्चनपादुके त्वाम् अन्तस्तृतीयनयनैः स्वयमुत्तमाङ्गैराविर्भविष्यदतिरिक्तमुखाम्बुजैर्वा न्यस्यन्ति रङ्गरसिकस्य विकारकाले वारक्रमेण कृतिनो मणिपादुके त्वां रङ्गेश्वरे समधिरूढविहङ्गराजे मादङ्गराजविधृतां मणिपादुके त्वाम् अन्वासदे विधृतचारु सितादपत्रास्वर्गौ कस्य सुभगचामरलोलहस्ताः विष्णोः पदं गदिवशादपरित्यजन्तीं लोकेषु नित्यविषमेषु समप्रचाराम् अन्वेदुमर्हति धृतामखिलैः सुरेन्द्रैर्गङ्गा कथं नु गरुडध्वजपादुके त्वां भिक्षामपेक्ष्य धनुजेन्द्रगृहं प्रयादुर्गुप्त्यै गवां विहरतो वहतश्च दूत्यं तत्तादृशानि चरणावनि रङ्गभर्तुस्त्वत्सङ्गमेन सुभगानि विचेष्टितानि निर्व्यज्यमाननवताललयप्रधिम्ना निर्यन्त्रणेन निजसञ्चरणक्रमेण मृद्नासि रङ्गनृपतेर्मणिपादुके त्वं दुःखात्मकान् प्रणमतां दुरितप्ररोहान् नित्यं य एव जगतो मणिपादरक्षे सत्तास्थितिप्रयतनेषु परं निदानं सोऽपि स्वतन्त्रचरितस्त्वदधीनवृत्तिः का वा कथा तदितरेषु मिदं पचेषु
निर्विष्टनागशयनेन परेण पुंसान्यस्ते पदे त्वयि पदावनि लोकहेतोः स्वर्गौकसां त्वदनुधावनतत्पराणां सद्यः पदानि विपदामपदं भवन्ति। मालिनी शरदुपगमकाले सन्ध्यजन् योगनिद्रां शरणमुपगतानां त्राणहेतोः प्रयास्यन् जलधि दुहितुरङ्गान्मन्दमादाय देवि त्वयि खलु निदधाति स्वं पदं रङ्गनाथः। स्पृशसि पदसरोजं पादुके निर्विखादं प्रविशसि च समस्तां देवि शुद्धान्तकक्ष्याम् अपरमपि मुरारेः पूर्वमाभीरकन्या स्वभिसरणविधीनामग्रिमा साक्षिणी त्वं प्रतिभवनमनन्ये पादुके त्वत्प्रभावाद्विविधवपुषि देवे विभ्रमद्यूतकाले अभिलषित सपत्नी गेहयात्राविखातं ग्लहयदिरहसि त्वां षोडशस्त्रीसहस्रम् तडभुवि यमुनायाश्चन्नवृत्ते मुकुन्दे मुहुरधिगमहेदोर्मुह्यतां यौवनानां शमयितुमलमासीच्छङ्गचक्रादिचिह्ना प्रतिपदविचिकित्सां पादुके पद्धतिस्ते अधिगतबहुशाखान् मञ्चुवाच शुकादीन् सरसिजनिलयायाः प्रीतये सङ्ग्रहीतुं प्रकटितगुणजालं पादुके रङ्गबन्धोरुपनिषदडवीषु क्रीडितं त्वत्सनाथं मुनिपरिषदिगीतं गौतमीरक्षणं ते मुहुरनुकलयन्तो मञ्जुवाच शकुन्ताः उषसि निजकुलायादुद्धिता दण्डकेषु स्वयमपि पदरक्षे स्वैरमाम्रेडयन्ति यमनियमविशुद्धैर्यन्न पश्यन्ति चित्तैः श्रुतिषु चुलुकमात्रं दृश्यते यस्य भूमा सुलभनिखिलभावं मांसदृष्टेर्जनस्य स्वयमुपहरसि त्वं पादुके तं पुमांसं निधिमिव निरपायं त्वामनादृत्यमोहादहमिव मम दोषं भावयन् क्षुद्रमर्धं मयि सदि करुणायाः पूर्णपात्रे त्वया किं परमुपगमनीयः पादुके रङ्गनाथ कमपि कनकसिन्धोत्सैकदे सञ्चरन्तं कलशजलधिकन्यामेदिनी दत्तहस्तम् अनिशमनुभवेयं पादुके त्वय्यधीनं सुचरितपरिपाकं सूरिभिः सेवनीयं परिसरमुपयादा पादुके पश्यमाधकरणविलयखेदात् कान्तिशीके विवेके पुरुषमुपनयन्ती पुण्डरीकाक्षमग्रे पुनरुदरनिवासक्लेशविच्छेदनं नः मन्दाक्रान्ता सा मे भूयात् सपदि भवती पादुके तापशान्त्यै यामारूढो दिवमिव शुभैः सेव्यमानो मरुद्भिः सौदामिन्या सह कमलया
सह्यजा वृद्धिहेधुः काले काले चरति करुणा वर्षुखः कृष्णमेघः सत्याल्लोकात् सकलमहितास्तानदो वारकूणां सङ्गे मादः समधिकगुणं सैकतं सह्यजायाः पूर्वं पूर्वं चिरपरिचितं पादुके यत्यजन्त्या नीदो नादस्तदिदमितरन्नीयते न त्वयासौ अग्रे देवि त्वयि सुमनसामग्रिमैरन्तरङ्गैर्विन्यस्तायां विनयगरिमावर्जितादुत्तमाङ्गाद दत्ते पादं दरमुकुलिदं त्वत्प्रभावादिशङ्गी देवश्रीमान् धनुजमधनो जैत्रयात्रास्वनन्यः पौरोदन्तान् परिकलयितुं पादुके सञ्चरिष्णोर्व्यक्ता वशिकविशिखावर्तिनी रङ्गभर्तुः वेलातीतश्रुतिपरिमलैर्व्यक्तिमभ्येदि काल्ये विन्यासस्ते विबुधपरिषन्मौलिविन्यासदृश्यैः आसंस्काराद्विजपरिषदा नित्यमभ्यस्यमाना श्रेयो हेदुशिरसि जगतस्थायिनी स्वेन भूम्ना रङ्गाधीशे स्वयमुदयिनि क्षेप्तुमन्धं तमिश्रं गायत्रीव त्रिचतुरपदा गण्यसे पादुके त्वं मञ्जुभाषिणि भवतीं परस्य पुरुषस्य रङ्गिणो महिमानमेव मणिपादुमन्महे कथमन्यथा स्वमहिमप्रतिष्ठितः प्रतितिष्ठति त्वयि पदात् पदं प्रभुः तिथिरष्टमी यदवतारवैभवात् प्रथमा तिथिस्त्रिजगदामजायत मणिपादुके तमुपनीय वीथिका स्वतिथीकरोषि तदनन्यचक्षुषाम् शिखरिणि अपारप्रख्यादे रशरणशरण्यत्वयशसा ननु त्वं रङ्गेन्दोश्चरणकमलस्यापि शरणं यया लभ्यः पङ्गुप्रभृतिभिरसौ रङ्गनगरप्रतोलीपर्यन्ते निधिरनखवाचां निरवधिः शार्दूलविक्रीडितम् तत्तद्वास गृहाङ्गणप्रणयिनः श्रीरङ्गशृङ्गारिणो वाल्लभ्यादविभक्तमन्तरगतिस्त्वं मे गतिः पादुके लीलापङ्कजहल्लकोत्पलगलन्माध्वीकसे कोधिता यत्रामोदविकल्पना विवृणुते शुद्धान्तवारक्रमं गीति सम्भवदुपादरक्षे सत्यसुपर्णादिरौपवाह्यगणः यात्रासु रङ्गभर्तुः प्रथम परिस्पन्दकारणं भवति इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे सञ्चारपद्धतिरेकादशी। ॐ